अयि भोः लिनक्स मध्ये जनरल पर्पस यूटिलिटीज़ इत्यस्य स्पोकन ट्यूटोरियल मध्ये भवतां स्वागतम्। वर्गेऽस्मिन् लिनक्स इत्यस्य अधिकोपयोगिनां प्राथमिकादेशानां विषये ज्ञास्यामः। अस्य अभ्यासस्य प्रमुखप्रयोजनं नाम लिनक्स मध्ये कार्यस्य आरम्भः एव। प्रथमतया यः आदेशः दृश्यते सः एचो इति आदेशः अस्ति। लिनक्स आदेशाः कथम् अक्षरसंवेदिनः भवन्ति इति अवधानं यच्छन्तु। अत्र सर्वे आदेशाः अथवा तेषां विकल्पाः लघ्वक्षरैः भवन्ति। यदि न सन्ति तर्हि सूचितमस्ति। पटले कस्यचित् सन्देशस्य प्रदर्शनाय अस्य आदेशस्य उपयोगं कुर्मः। टर्मिनल इत्यस्य उद्घाटनप्रक्रिया तु अतीते अध्याये विवृता अस्ति। प्रॉम्प्ट् इत्यत्र एचो स्पेस् हेल्लो वर्ल्ड इति टङ्कयित्वा enter नुदन्तु। एतत् साम्प्रदायिकं हेल्लो वर्ल्ड इति सन्देशं प्रदर्शयति। एचो आदेशं वयम् अस्थिरमौल्यं प्रदर्शयितुम् अपि प्रयोक्तुं शक्नुमः। प्रॉम्प्ट् इत्यत्र एचो $, इति शेल इति च बृहदक्षरैः टङ्कयित्वा enter नुदन्तु। अनेन प्रस्तुतोपयोगि शेल विषये ज्ञायते। वयम् एचो आदेशेन सह एस्केप सीक्वेंसेस् इत्येतत् अपि उपयोक्तुं शक्नुमः। एतदर्थम् अस्माभिः लिनक्स मध्ये -e इति विकल्पः प्रयोक्तव्यः भवति। सामान्ये एस्केप सीक्वेंसेस् मध्ये tab निमित्तं \t इति, नवपङ्क्तिनिमित्तं \n इति, प्रॉम्प्ट् इत्येतत् समानपङ्क्तौ प्रदर्शयितुं \c इति च नुदन्तु। enter करणात् प्राक् यदि त्वरितसन्देशः अपेक्षितः तर्हि एतत् उपयोगि भवितुम् अर्हति। प्रॉम्प्ट् इत्यत्र एचो स्पेस् -e इति enter a command इति सिंगल कोट मध्ये अपि च \c इति टङ्कयित्वा enter नुदन्तु। वयमत्र enter a command इति मुद्रणानन्तरं समानपङ्क्तौ प्रॉम्प्ट् प्रदर्शितमस्ति इति पश्यामः। अत्र भवन्तः लिनक्स कर्नेल इत्यस्य कतमसंस्करणम् उपयुज्यते इति ज्ञातुम् इच्छेयुः। एतत् तथा च अस्य यन्त्रस्य अन्यगुणलक्षणान् ज्ञातुम् अस्माकं समीपे uname इति आदेशः अस्ति। प्रॉम्प्ट् इत्यत्र uname स्पेस् -r इति टङ्कयित्वा enter नुदन्तु। भवतः यूजरनेम किम् इति ज्ञातुं प्रॉम्प्ट् इत्यत्र who स्पेस् am स्पेस् I इति टङ्कयित्वा enter नुदन्तु। यथार्थतया एतत् who आदेशात् उपलभ्यते, यच्च यन्त्रस्य सद्यः प्रयोक्तॄणां सूचीं निर्माति। यदि भवतां यन्त्रं बहूपयोगी अस्ति तर्हि कदाचित् भवतां कूटसङ्ख्या भञ्जिता भवेत्, तदा भवन्तः कूटसङ्ख्यां परिवर्तयितुम् इच्छेयुः। तन्निमित्तम् अस्माभिः सह पासवर्ड आदेशः अस्ति। प्रॉम्प्ट् इत्यत्र पासवर्ड इति टङ्कयित्वा enter नुदन्तु। यदा भवन्तः आदेशमिमं टङ्कयन्ति तदा यन्त्रं वर्तमानकूटसङ्ख्यां टङ्कयितुं सूचयति। अत्राहं यन्त्रस्य वर्तमानकूटसङ्ख्यां टङ्कयामि। यदि टङ्कितं सम्यगस्ति तर्हि नूतनकूटसङ्ख्यां टङ्कयन्तु। अपि च तत् पुष्ट्यर्थं पुनः तमेव टङ्कयन्तु। परं वर्तमानकूटसङ्ख्या विस्मृता चेत् किं करणीयम्? एवं सत्यपि कूटसङ्ख्यां परिवर्तयितुं शक्नुमः, वर्तमानकूटसङ्ख्याज्ञानं विनापि। परं तत् केवलं रूट यूजर द्वारा भवितुम् अर्हति। इदानीं रूट यूजर नाम कः इति प्रश्नः। सः कश्चन विशेषाधिकारयुक्तः उपयोक्ता अस्ति। सादृश्यं कल्पयन्तः वयम् एवं वक्तुं शक्नुमः यत् रूट यूजर इत्येषः विंडोज मध्ये विद्यमानेन प्राशासनिकोपयोक्त्रा तुल्यः अस्ति इति। भवन्तः उपकरणेऽस्मिन् दिनाङ्कं समयं च ज्ञातुमिच्छेयुः। तदर्थम् अस्मत्सविधे date आदेशः अस्ति। टर्मिनल इत्यत्र date इति टङ्कयित्वा enter नुदन्तु। एतत् यन्त्रस्य वर्तमानौ समयदिनाङ्कौ प्रदर्शयति। अत्र वयं दृष्टवन्तः यत् date इति आदेशात् दिनाङ्केन सह समयः अपि प्रदर्शितः। एवम् एषः आदेशः बहूपयोगी बहुविकल्पवान् च अस्ति। प्रॉम्प्ट् मध्ये date स्पेस् प्लस् % चिह्नं बृहत् T इति टङ्कयित्वा enter नुदन्तु।
अनेन होरा निमेषः क्षणम् इति प्रारूपेण केवलं समयः फलितं भवति। प्रॉम्प्ट् इत्यत्र डेट स्पेस् प्लस् पर्सेन्टेज चिह्नं लघु h इति टङ्कयित्वा enter नुदन्तु। अनेन मासनाम दृश्यते। प्रॉम्प्ट् इत्यत्र डेट स्पेस् प्लस् पर्सेन्टेज चिह्नं लघु m इति टङ्कयित्वा enter नुदन्तु। अनेन मासस्य नाम संख्यारूपेण फलितं भवति। अत्र 02 इति फेब्रुअरी मासस्य संख्या अस्ति। भवद्भिः प्राप्तेन फलितेन सह इमं तोलयन्तु। प्रॉम्प्ट् इत्यत्र डेट स्पेस् प्लस् पर्सेन्टेज चिह्नं लघु y इति टङ्कयित्वा enter नुदन्तु। एतेन वर्षसङ्ख्यायाः अन्तिमाङ्कद्वयं फलितं भवति। अधुनोक्तविकल्पद्वयं संयुज्यापि लेखितुं शक्यते। उदाहरणार्थं प्रॉम्प्ट् मध्ये डेट स्पेस् प्लस् इति डबल कोट मध्ये पर्सेन्टेज चिह्नं लघु h पर्सेन्टेज चिह्नं लघु y च टङ्कयित्वा enter नुदन्तु। अत्र अधुना फेब्रुअरी 11 इति दर्शयति। एतत् सम्बद्धः अपरः आदेशः नाम काल आदेशः। यद्यपि आदेशोऽयं सामान्यः नास्ति, तथापि एतत् कस्यचिदपि वर्षस्य मासस्य दिनदर्शिकां द्रष्टुम् अस्मभ्यं साहाय्यं करोति। वर्तमानमासस्य दिनदर्शिकां द्रष्टुं प्रॉम्प्ट् मध्ये काल इति टङ्कयित्वा enter नुदन्तु। अन्यस्य कस्यचन मासस्य दिनदर्शिकां द्रष्टुं यथा 2070 डिसेम्बर मासस्य दिनदर्शिका द्रष्टव्या चेत् प्रॉम्प्ट् इत्यत्र काल स्पेस् 12 स्पेस् 70 इति टङ्कयित्वा enter नुदन्तु। एतेन 2070 वर्षस्य डिसेम्बर मासस्य दिनदर्शिका दृश्यते। पुरोगमनात् प्राक् वयं फाइल्स् डायरेक्टरीस् इत्यनयोः विषये किञ्चित् जानाम। लिनक्स मध्ये प्रायेण सर्वमपि फाइल रूपेणैव अस्ति। अधुना किं नाम फाइल इति प्रश्नः। नित्यजीवने तु फाइल नाम तत् यत्र च पत्राणि सङ्गृह्यन्ते। तद्वदेव लिनक्स फाइल अपि किञ्चन विषयसङ्ग्राहकं वर्तते। इदानीं डायरेक्टरी इत्युक्ते किम्? एवं वक्तुं शक्नुमः यत् डायरेक्टरी इति किञ्चन स्थानमस्ति यत्र फाइल्स् अपि च सब डायरेक्टरीस् भवन्ति। एतत् फाइल्स् इत्येतानि व्यवस्थितरूपेण संस्थापयितुं साहाय्यं करोति। एनमेव वयं विंडोज मध्ये फोल्डर्स् इति कथयामः। यदा वयं लिनक्स मध्ये प्रविशामः तदा स्वाभाविकतया होमे डायरेक्टरी मध्ये भवामः। होमे डायरेक्टरी इत्यस्य दर्शनार्थं प्रॉम्प्ट् इत्यत्र एचो स्पेस् $, इति होमे इति बृहदक्षरैः च टङ्कयित्वा enter नुदन्तु। अग्रिमादेशः अस्मभ्यं वर्तमानस्य डायरेक्टरी विषये ज्ञातुं साहाय्यं करोति। सोऽस्ति pwd आदेशः, यश्च वर्तमानं डायरेक्टरी ज्ञापयति। प्रॉम्प्ट् इत्यत्र pwd इति टङ्कयित्वा enter नुदन्तु। यदा डायरेक्टरी विषये जानीमः तदा अस्य अन्तः विद्यमानानां फाइल्स् अपि च सब डायरेक्टरीस् इत्येतेषां विषये ज्ञातुमिच्छामः। तन्निमित्तं ls आदेशम् उपयुञ्ज्महे, यश्च लिनक्स अपि च यूनिक्स मध्ये व्यापकरूपेण उपयुज्यते। ls इति आदेशं टङ्कयित्वा enter नुदन्तु। अधुना फलितं पश्यन्तु। फाइल्स् अपि च सब डायरेक्टरीस् सामान्यतया विविधवर्णेषु दृश्यन्ते। ls इति आदेशः बहुमुखी बहुविकल्पवान् च अस्ति। तेषु कतिचन पश्याम। प्रॉम्प्ट् इत्यत्र ls स्पेस् -all इति टङ्कयित्वा enter नुदन्तु। एषः सर्वविधैः फाइल इत्येभिः समं गुप्तानि अपि फाइल्स् दर्शयति। अत्र गुप्तस्य फाइल इत्यस्य नाम बिन्दुना आरभ्यते। यदि वयं न केवलं फाइल दर्शनम् अपि तु इतोप्यधिकविषयं ज्ञातुमिच्छामः तर्हि -l इति आदेशद्वारा प्राप्तुं शक्नुमः। प्रॉम्प्ट् इत्यत्र ls स्पेस् लघु l इति च टङ्कयित्वा enter नुदन्तु। एतेन फाइल इत्यस्य अनुमतिः, तस्य स्वामिनः नाम, बाइट्स् मध्ये तस्य परिमाणं, अन्तिमसंशोधनसमयः इत्यादि विवरणं फलितं भवति। अस्य विकल्पस्य विवरणम् अस्मात् पाठ्यक्रमात् बहिः अस्ति।
एलएस इति आदेशं बहुभिः विकल्पैः सह उपयोक्तुं शक्नुमः यद्विषये अनन्तरं पश्यामः एतेषां विवरणानां केवलं पटले प्रदर्शनस्य अपेक्षया क्वचित् फाइल इत्यस्मिन् सङ्गृह्णीयाम यथार्थतया वयं कस्यचिदपि आदेशस्य फलितम् एवं फाइल इत्यस्मिन् सङ्गृहीतुं शक्नुमः आदेशः तदनु राइट एंगल ब्रैकेट तदनु फाइल इत्यस्य नाम टङ्कयन्तु अर्थात् एलएस स्पेस् माइनस् लघु l स्पेस् राइट एंगल ब्रैकेट स्पेस् फाइलइन्फो इति टङ्कयित्वा enter नुदन्तु अधुना सर्वेषां फाइल अपि च डायरेक्टरीज़ इत्येतेषां विवरणं फाइलइन्फो इति नामके फाइल मध्ये प्रविशति परं फाइल इत्यस्मिन् विद्यमानसामग्रीः कथं द्रष्टुं शक्नुमः एतन्निमित्तम् एव अस्ति कैट् इति आदेशः अथ कैट् स्पेस् अपि च फाइल नाम टङ्कयन्तु अत्र तु फाइलइन्फो इति फाइल नाम अस्ति अपि च enter नुदन्तु अधुना भवन्तः सामग्रीः द्रष्टुं शक्नुवन्ति यथार्थतया फाइल इत्यस्य निर्माणमिति कैट् आदेशस्य अपरः मुख्यः उपयोगः अस्ति तन्निमित्तं प्रॉम्प्ट् इत्यत्र कैट् स्पेस् राइट एंगल ब्रैकेट स्पेस् फाइलनेम अर्थात् फाइल1 इति टङ्कयित्वा enter नुदन्तु यदा वयं enter नुदामः तदा आदेशः कस्यचन निवेशस्य प्रतीक्षां करोति वयं यत्किञ्चिदपि निवेशरूपेण टङ्कयामः तत्सर्वं फाइल इत्यस्मिन् लेखितं भवति अतः यत्किञ्चित् टङ्कयन्तु अधुना निवेशस्य समाप्त्यर्थं enter नुदन्तु अधुना समानकाले Ctrl अपि च D इत्येतौ पिञ्जौ नुदन्तु यदि फाइल नाम अर्थात् अत्र फाइल1 इत्येतत् पूर्वमेव अस्ति तर्हि नूतननिवेशः पुरातने आदिष्टो भवति यदि पूर्वं विद्यमानस्य फाइल1 नामकस्य फाइल इत्यस्य अन्ते एव इममपि निवेशयितुम् इच्छन्ति तर्हि प्रॉम्प्ट् इत्यत्र कैट् स्पेस् डबल राइट एंगल ब्रैकेट स्पेस् फाइल1 इति टङ्कयित्वा enter नुदन्तु अत्र इतोपि बहवः आदेशाः सन्ति येषां विषये चर्चयितुं शक्नुमः परम् अधुना अत्रैव सीमितं कुर्मः यथार्थतया अधुनोक्तेष्वपि आदेशेषु इतोपि बहवः विकल्पाः सम्भावनाश्च सन्ति ये च अत्र न चर्चिताः इदानीं वयम् अस्य वर्गस्य अन्ते स्मः स्पोकेन ट्यूटोरियल् इत्ययं प्रकल्पः टाल्क् तो a टीचर इत्यस्य प्रकल्पस्य भागः अस्ति यस्य विषये राष्ट्रियसाक्षरतामिशन् इति संस्था ICT इत्यस्य माध्यमेन कर्तुं समर्थितवती अस्ति अधिकविवरणं निम्नलिखिते जालपुटे उपलभ्यमस्ति अस्याः प्रतेः अनुवादकर्त्री संस्कृतभारती अस्ति अस्य प्रवाचकः IIT बाम्बेतः वासुदेवः आपृच्छ्यते धन्यवादः